आत्मने नमः। अथ विष्णुसहस्रनामस्तोत्रम् यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्रान्तनवम् पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् सोन्मत्तं कमर्चन्तः प्राप्नुर्मानवाः शुभम्। ओ धर्मः सर्वधर्माणां भवतः परमो मतः। मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवामनन्तं पुरुषोत्तमम्। जगत्प्रभुं देवदेवामनन्तं पुरुषोत्तमम्। नाम सहस्रेण पुरुषः सततोत्थितः त्वमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्। न्यायस्तु नमस्यश्च यजमानस्तमेव च अनादिधनं विष्णुं सर्वलोकमहेश्वरम्। लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम्। लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्वैरचेन्नरः सदा परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्मा परमय्यो परायणः। पवित्राणां पवित्रय्यो मङ्गलानां च मङ्गलम्। दैवतं देवतानां च भूतानां यो भयः यतः सर्वाणि भूतानि भवन्त्यादि युगागमे। यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणुवापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी चेत्रज्ञोऽक्षर एव च योगो योगविदान्येता प्रधानो पुरुषेश्वरः। नरसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतानुर्निरव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्मरः। अनादिनिधनो दाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो वरप्रभुः। विश्वकर्मा मनुस्पष्टास्तविष्टस्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रदर्शनः। स्मृतकुब्धामा पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः। उत्तमोदरादर्शः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्मा विष्णुरेताः प्रजाभवः। अहः संवत्सरो ज्ञानः प्रत्ययः सर्वदर्शनः। अतः सर्वेश्वरः सिद्धः सिद्धिस्तर्वानिरर्चितः। विश्वक्सेनो जनार्दनः लोकाध्यक्षस्तुराध्यक्षो धर्माध्यक्षः कृताकृतः। राजश्रुभजनं भोक्ता सहिष्णुः जगदाधिजः। उपेन्द्रो वामनः प्रांशो नमोघः शुचिरोर्जितः। वेद्यो वैद्यस्तदा योगी वीरः माधवो मधुः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। महेश्वासो मही भर्ता श्रीनिवासस्तदाङ्गतिः।
स्कन्दो गोविन्दो गोविदाम्पति परेचर्नमना हंसः सुवर्णो भुजगोत्तमः नामस्वपाः पद्मनाभः प्रजापतिः मृत्युस्तर्वसिंहः सन्धाता सन्धिमां स्थिरः शास्ता विश्वात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यस्तत्यपराक्रमः निमिषः सर्वे वाचस्पतिरुदानति अग्निर्नामणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राख्या सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः संवर्तको वन्दे रजतो नरडीधरः संप्रसादः प्रसन्नात्मा विश्वदिग्विश्वभुग्विभुः सकला सत्कृतः सागरजन्मनारायणो नरः असङ्ख्येयप्रमेयात्मा शिष्टशिष्टकृच्छुचिः सिद्धसङ्कल्पा सिद्धिदः सिद्धिसाधनः विशाहीर्षभा विष्णुर्सपर्वा विश्वोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुधरो वाग्मी महेन्द्र वसुधवसुः एकरूपो बृहद्रूपा श्रीष्पृष्टप्रकाशनः ओजस्ते ज्योतिर्धरप्रकाशात्मा प्रतापनः स्पष्टाक्षरो वन्द्रश्चन्द्राश्रुभास्करोद्भिः अमृतामृद्भव भानुष्य शमिन्धुस्वरेश्वरः सेतो सत्यधर्मः भूतभव्यभवन्नाथः पवनः पावनो नरः कामप्रभुः युगादिर्युगावर्तो नैकवायो महाशनः सहस्रादिन्नन्तदित् इष्टाविशिष्टशिष्टेश्वरश्रीकण्डीरौसः क्रोधकृत्कर्ता विश्वमाहुर्महीधरः अतिरः प्रतिरः प्राणः प्राणदो वासवानुजः मान्यदृष्टानामप्रवृत्ता प्रतिष्ठिनः स्कन्दस्कन्दधरो धुर्यो भरतो वायुवाहनः वासुदेवो बृहद्भारो राग्निदेव पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः मूलाशतावर्ता पद्मे पद्मानिवेक्षणः पद्मकालमारविन्दाक्षः पद्मगर्भः शरीरभृत् महाधनरत्नो वृद्धात्मा महाक्षो गरुडध्वजः अतुलक्ष्यणभो भीमस्तमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विषयो रोहितो मार्गो यजुर्दामोदरः सहः वीरो महाभागो वेगवान् विकाशनः क्षोभणो देव श्रीगुरवः परमेश्वरः कारणं कारणं करता विकर्ता महनो मुहः व्यवस्थाय व्यवस्थानस्थानस्थानतो ध्रुवः परमस्पष्टः स्पष्टः पृष्टः सुलेक्षणः नामो विरामो विरजो राजो नीयोदयोदयः वीराशक्तिमतान् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणतः प्रणवः प्रभुः हिरण्यगर्भाशत्रुघ्नो व्याप्तो वायुर्नमोक्षणः ऋतुसुदर्शनः कालः परमेष्ठी परिग्रहः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः स्थावस्थानुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः निर्वीणस्थविष्टो भूधर्मयूपो महामखः नक्षत्रे क्षमश्चामा समीहनः यज्ञैज्यो महेज्यश्चाकृतस्तत्रं सुताङ्गतिः मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुखदस्तुभस्तुभस्तुभस्तुभस्तुभे मनोहरो चित्रोदो वीरबाहुर्विदारणः पावनस्वशौर्यापीनैकात्मानैककर्मकृत् वत्सरो वत्सरो वत्सी यज्ञगर्भो धनेश्वरः धर्मकृद्धर्मे सदसक्षरमक्षरम् अभिज्ञाताशास्त्रविदाता रतलक्षणः नमस्तिदेविस्तस्वत्थः सिंहो भूतमहेश्वरः देवो महादेवो देवेशो देवभूतः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः भूतवृद्भोक्ता कवीन्द्रो भूतदक्षिणः सोमपामृतमस्तमः पुरुषपुरुषोत्तमः प्रयोदयः सत्यसन्दोदाशारा सर्पमापति जीवो विनयः साक्षी मुकुन्दोमितविक्रमः निरन्तात्मा महोदधीशयोतः अजो महारस्वाभाव्योजितामित्रः प्रमोदरः नन्दनोनन्दा सत्यधर्मा विक्रमः महर्षिः कपिलाचार्यः कृतियोपतिः स्त्री तथा दक्षो महाशङ्का कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी योगवीरो गहना गुप्तश्च चकराग्रा मेधास्वाङ्गोजलः कृष्णो जलस्तङ्कर्षणोत्थितः वारणो गच्छा पुस्तराक्षो महावनः भगवान् भगवानिन्दीवनमाली हलायुधः आदित्यो ज्योतिरादित्या सहिष्णुर्गतिसत्तमः धन्वाकण्ठवर्षुर्दारुणो द्रविणप्रदः निष्पृक्षितविग्रहव्रासो वाचस्पतियलोदिनः सामासामस्सामानिर्वाणं भेषजं धिसः संज्ञासविच्छभाषान्तो निष्ठाशान्तिर्परायणः शुभानश्चाकृतस्नश्चाकूलः कुवलेशयः गोपतिर्गोप्ता क्षमाक्षो विषप्पयः अनिवर्ते निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः परिवर्तवक्षाशरीरवासा
श्रीश श्रीनिवास श्रीनिधि श्रीभावनः श्रीधरश्रीकरश्रेय श्रीमाल्लोकत्रयाश्रयः कुशलसङ्गश्युतानन्दोऽनन्दज्योतिर्गणेश्वरः आत्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः सर्वतस्तक्षुहरीशश्चात्मतस्थिरः भूषणो भूतर्विशोकः शोकनाशनः अर्थसिद्धार्जितः कुम्भः शुद्धात्मा विशोधनः प्रतिरथा प्रद्युम्नो मितिविक्रमः कालनेमिनिहा वीरश्रौरिष्ठूरजनेश्वरः आत्मा त्रिलोकेशः केशवः किशिराहरिः कामदेवः कामपालः कामेकान्तः कृतागमः वीरो नमितो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मणो ब्राह्मी ब्रह्मण्यो ब्रह्मप्रक्रियः महाक्रमा महाकर्मा महातेजा महोरगः महायज्वा महायज्ञो महाहविः अभ्यस्तमप्रियस्तोत्रस्तुतिस्तोतारणप्रियः पुरेता पुण्या पुण्यकीर्तननामयः सुरेता वसुप्रदः वसुदेवो सर्वसुमनाहविः सद्गतिस्तत्कृतिस्तत्ता सद्भोरिस्तत्परायणः श्रेष्ठा सन्निवासस्तु यावनुः भूतवासुदेवः सर्वासुनिलयो नदः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् एकोनैकः तत्पदमनुत्तमम् माधवो भक्तवत्सलः सवरवर्णो हेमाङ्गो वराङ्गश्चन्दराङ्गदी अमानीमानदो मान्यो लोकस्वामी त्रिलोकधरे तेजो विशोद्युतिधरः सर्वशस्त्रभृताम्बरः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः समावर्तो निवृत्तात्मा दुर्दयो दुरतिक्रमः भाङ्गो लोकसारङ्गस्तन्तुस्तन्तुवर्धनः उद्भवस्सुन्दरस्सुन्दरत्नलाभस्सुलोचनः पुरवरन्दुरक्षाभ्यः सर्ववागीश्वरेश्वरः पुरः पुण्यः परजन्यः पावनोदिलः सुलभस्वृतस्तिद्धः शत्रुदिच्छत्रुतापनः चारूणां प्रणिसूदनः सहस्रातिसप्तजिह्वः सप्तैधास्तप्तवाहनः भारतकृतो योगी योगीशः सर्वकामदः गङ्गादमयितानमः सत्त्वगां सात्विकः सत्यः सत्यधर्मपरायणः अनन्तोऽन्तर्भोक्तात्मनोनैकजोग्रजः सनातनतमः कपिलः कपिरव्ययः रौद्रः कुण्डले चक्रे विक्रम्योचितशरासनः अक्रूरः पेषणो दक्षो दक्षिणः क्षविणाम्बरः उत्तानवादुष्कृतिः पुण्योदस्वप्ननाशनः अनन्तरूपोऽनन्तश्रीर्जगमन्युर्भयापहः राधिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः आधारनिलयो धाता पुष्पः सप्रजागरः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः भूर्भवस्तस्तुतस्तास्तविता प्रणिरामः यज्ञसाधनः आत्मयोनिस्वयं जातो वैखानस्तामगायनः शङ्खभिन्नन्दगीचक्रीशारङ्गधन्वागदाभरः सर्वप्रहरणायुधो नम इति नाम नाम सहस्रं दिव्यानामशेषेण प्रकीर्तितम् राघवं प्राप्नुयात् किञ्चित् सौपुत्रेह च मानवः वैश्यो धनसमृद्धस्याच्छूद्रस्तुकमवाप्नुयात् कामानवाप्नुयात् कामे प्रजातीत प्राप्नुयात् प्रजाम्
तस्यानां नामेतत् प्रकीर्तये प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च श्रियमाप्नोति श्रेयः प्राप्नोति निरुत्तमम् मनोयं प्रतिदाप्नोति वेद्यन्ते तश्च विदिनते भवत्यरोगोद्यतिवान् बलरूपगुणान्वितः रोगार्थमुच्यते रोगाद्बद्ध्वामुच्येत बन्धनात् भयान्मुच्येत वीतस्थोमुच्येतापन्नः दुर्गायतितरत्याशु पुरुषः पुरुषोत्तमम् नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मध्य वासुदेवपरायणः न वासुदेवभट्टानामशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधि भयत्रयो पदायते वैष्णवं वदेयानः शुद्धा भक्तिसमन्वितः हरि ओम तत्सत् हरि ओम तत्सत्